असञ्चयवान् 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 अग्नदेवाय वे सूर्याय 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 ब्रह्मणे प्रजापतये ब्रह्मणे प्रजापतये ब्रह्मणे प्रजापतये ब्रह्मणे प्रजापतये ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः चन्द्रमसे नक्षत्रेभ्यः चन्द्रमसे नक्षत्रेभ्यः चन्द्रमसे नक्षत्रेभ्यः चन्द्रमसे नक्षत्रेभ्यः अर्धभ्यः संवत्सराय अर्धभ्यः संवत्सराय अर्धभ्यः संवत्सराय अर्धभ्यः संवत्सराय अर्धभ्यः संवत्सराय वरुणायारुणायेति व्रतहोमाः वरुणायारुणायेति व्रतहोमाः वरुणायारुणायेति व्रतहोमाः वरुणायारुणायेति व्रतहोमाः वरुणायारुणायेति व्रतहोमाः प्रवर्ग्यवदादेशः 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 अरुणाः काण्डऋषयः अरुणाः काण्डऋषयः अरुणाः काण्डऋषयः अरुणाः काण्डऋषयः अरुणाः काण्डऋषयः अरण्येधीहीरम् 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 भद्रं कर्णेभिर्दिद्वेजपित्वा भद्रं कर्णेभिर्दिद्वेजपित्वा भद्रं कर्णेभिर्दिद्वेजपित्वा भद्रं कर्णेभिर्दिद्वेजपित्वा भद्रं कर्णेभिर्दिद्वेजपित्वा